ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अव्ययीभावसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे गतपाठः तृतीयः पाठः प्रवृत्तः। अस्मिन् पाठे आदौ तावत् इवेन समासो विभक्तिलोपश्च इति वार्तिकगतः विचारः पठितः। किमर्थम् एष समासः विधीयते इति तत्र अस्माभिः व्याख्यायां पठितं। तत्र पूर्वपदस्य प्रकृतिसिद्धस्वरश्च भवति न तु समासस्वरः इति वक्तव्यम् इति अर्थः इति उक्तं। जीमूतस्येव जीमूतस्य इव तत्र जीमूतस्य इति षष्ठ्याः सुबोधातुप्रातिपदिकयोः इत्यनेन सूत्रेण लुक् न भवति इति पठितं। ततः अग्रे अव्ययीभावः इति अधिकारसूत्रं पठितं। नाम अव्ययीभावसमासः अधुना अस्माभिः पठ्यते इति अधिकारः। तत्र अन्यपदार्थे च संज्ञायाम् इत्यतः पूर्वं एतावत्पर्यन्तं पूर्वम् इति न एतावत्पर्यन्तं तत्र अव्ययीभावसमासप्रकरणं भवति। ततः अव्ययं विभक्तिसमीपसंवृद्धिवृद्ध्यर्थाभावात्यया सम्प्रतिशब्दप्रादुर्भावपश्चाद्यथानुपूर्व्ययौगपद्यसादृश्यसम्पत्तिसाकल्यान्तवचनेषु इति इदं सूत्रम् अस्माभिः पठितं पठ्यमानं वर्तते। अत्र अपदिशम् इति दिशयोः मध्ये इति कश्चन अर्थे अव्ययीभावसमासनिष्पन्नं रूपं साध्यते। तत्तु विभक्त्यादिषु अर्थेषु नान्तर्भवति इति कृत्वा, नाम सः अर्थः विभक्त्यादिषु अर्थेषु नान्तर्भवति इति कृत्वा एतेन ग्रन्थकारेण योगविभागाश्रयणं किञ्चन अत्र कृतं। योगविभागः कृतः। तत्र सूत्रद्वयम् अव्ययम् इत्येकं सूत्रं, विभक्ति इत्यादि अपरं सूत्रं। तत्र अव्ययं समर्थेन सह समस्यते, सः अव्ययीभावः इति अर्थः अस्य दृष्टः। दिशयोः मध्ये इति लौकिकविग्रहे, दिशा ओस् अप इति अलौकिकविग्रहे च प्रथमानिर्दिष्टं समास उपसर्जनम् इति तत्र सूत्रम् अस्माभिः अग्रे पठितं। नाम समासविधानं कृत्वा तत्र प्रातिपदिकसंज्ञा तदनन्तरं सुब्लुकी च सति। ततः समासशास्त्रे प्रथमानिर्दिष्टम् उपसर्जनसंज्ञं स्यात् इति अस्य अर्थः दृष्टः। उपसर्जनं पूर्वमिति अग्रिमेण सूत्रेण समासे उपसर्जनं प्राक् प्रयोज्यम् इति च अर्थः दृष्टः। एकविभक्तिचापूर्वनिपाते इत्यस्य विग्रहे यन्नियतविभक्तिकं तदुपसर्जनसंज्ञं स्यात् न तु तस्य पूर्वनिपातः इति च अर्थः दृष्टः अस्य सूत्रस्य। तत्र तदनन्तरं गोस्त्रियोरुपसर्जनस्य इति सूत्रं पठितम्। उपसर्जनं यः गोशब्दः स्त्रीप्रत्ययान्तञ्च तदन्तस्य प्रातिपदिकस्य ह्रस्वः स्यात् इति अर्थः दृष्टः। ततः अव्ययीभावश्च इति सूत्रान्तरम् अव्ययप्रकरणे यदस्माभिः पठितम् अष्टाध्याय्याः प्रथमपादस्थं, तेन अव्ययीभावसमासस्य अव्ययत्वं भवति इति। ततः प्रकृते यदा अपदिश इति शब्दात्, नाम ह्रस्वादिकं कृत्वा अप इत्यस्य पूर्वनिपातादिकं च विधाय अपदिश इति यल्लब्धं,
ततः विभक्तेः लोपः प्राप्यमाणः आसीत्, परन्तु सः विभक्तिलोपः नात्र अपेक्षितः। अतः अत्र तु काचित् विशिष्टैव व्यवस्था अपेक्षिता। तदर्थं सूत्रम् अत्र आरभ्यते। सूत्रं च तद् इत्थं भवति: नाव्ययीभावादतोऽन्त्वपञ्चम्याः इति। एवं खलु? तत्र सूत्रस्य अस्माभिः पदच्छेदः दृष्टः। अर्थः तु अस्य सूत्रस्य इतोपि द्रष्टव्यः वर्तते। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थम् आसन्: उपसर्जनभूतस्य गोशब्दस्य स्त्रीप्रत्ययान्तस्य चेति लभ्यते तदुभयं प्रातिपदिकस्य विशेषणं तदन्तविधिः तदाह उपसर्जनम् इत्यादिना। अत्र च शास्त्रीयम् एव उपसर्जनं गृह्यते, न तु अप्रधानमात्रं। कुमारीम् इच्छन् कुमारीव आचरन् वा ब्राह्मणः कुमारी इत्यत्र अतिप्रसङ्गात्। ततः अव्ययीभावश्च इति अव्ययत्वं, तथा च अव्ययीभावसमासात् उत्पन्नानां सुपाम् अव्ययादाप्सुपः इति लुक् स्यात् इति शङ्कायामाह नाव्ययीभावात् इति एतावत्पर्यन्तः भागः व्याख्यागतश्च अस्माभिः गते पाठे दृष्टः। अयम् अस्माकं क्रमे तत्र अव्ययीभावप्रकरणस्य तृतीयः पाठः सम्पन्नः। अधुना तावत् अव्ययीभावप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः पाठः, अग्रिमः पाठः आरब्धः भवति। व्याख्यातारं पश्यामः। अं तु अपञ्चम्याः इति छेदः, पदच्छेदः अस्माभिः गते पाठेऽपि कृतः आसीत्। नाव्ययीभावादतः इत्येकं वाक्यं, न अव्ययीभावात् अतः, नाम अदन्तात् अव्ययीभावात् इति भावः। कथयति अणिक्षत्रियार्षञितो योनिलुणियोः इत्यतः लुगित्यनुवर्तते। तद्धितेषु इदं सूत्रमग्रे पठिष्यते। अव्ययादाप्सुपः इत्यतः सुप इति च अता अव्ययीभावो विशेष्यते तदन्तविधिः इत्युच्यते। तदाह अदन्तादव्ययीभावात् सुपो न लुक् इति मूले अवलोक्यताम् सूत्रार्थः। अदन्तात् अव्ययीभावात् नाम अव्ययीभावसमासनिष्पन्नं पदं यदि अदन्तं किञ्चन वर्तते तर्हि तस्मात् सुपः न लुक्, सुपः लुक् न भवति। अं तु अपञ्चम्याः इति वाक्यान्तरं मूले अस्ति खलु। सुपः न लुक्, ततः अग्रे उक्तं तस्य तु पञ्चमीं विना अमादेशश्च स्यात् इत्युक्तं खलु। तत्र व्याख्याता कथयन्नस्ति अं तु अपञ्चम्याः इति वाक्यान्तरं पञ्चमी भिन्नस्य तु सुपः अमादेशः स्यात्, पञ्चम्यास्तु अं न भवतीति लभ्यते। एवं खलु, पञ्चम्याः तु अं न भवति। तदा तस्य पञ्चमीं विना अमादेशः इति। एवं खलु, नाम अकारान्तः अव्ययीभावसमासः यः, ततः यः उत्पन्नः सुपु, तस्य सुपः लुक् न भवति, परन्तु पञ्चमीं विभक्तिं विना अन्यः यः सुपु, यतोहि सुप्रत्याहारः अत्र विवक्षितः, तस्मिन् प्रत्याहारे पञ्चमी विभक्तिः या अस्ति ङसि ओसु ङसीभ्यां भ्यस्, तां पञ्चमीं विना अथवा पञ्चमी विभक्तिस्थं यत् प्रत्ययत्रयं वर्तते अथवा यत् सुप्रत्ययं वर्तते तद्विना अमादेशश्च स्यात्, नाम सर्वस्यापि स्थाने अम् इति आदेशः भवति। पञ्चम्याः स्थाने तु अम् इति आदेशः न भवति। सु औजस् अम् औक्षष्टाभ्यां भिस् ङेभ्यां भ्यस्, अपि च ङस् ओस् आम् ङि ओस् सुप्। आसु षट्सु विभक्तिषु यावन्तः सुपः वर्तन्ते तेषां स्थाने अम् इति आदेशः भवति। पञ्चम्याः स्थाने तु अम् इति आदेशो न भवति इत्युच्यते।
समीचीनं। कथयति अग्रे, अत्र अपञ्चम्याः इति प्रतिषेधोऽयम् अनन्तरत्वात् अमः एव भवति, न तु लुङ् निषेधस्यापि इति। अपञ्चम्याः इति निषेधस्तु अनन्तरत्वात् नाम अव्यवहितत्वात् अमः एव भवति, लुङ् निषेधस्य न भवति। एवञ्च अदन्तात् अव्ययीभावात् परस्य सुपो न लुग् किन्त्वमादेशः पञ्चम्यास्तु लुग् अमादेशश्च न भवति इति स्थितिः इति। सूत्रे एतत् सूचनार्थमेव तु शब्दः। पञ्चम्यास्तु लुग् अमादेशश्च न भवति इति एतादृशीं सूचनां कर्तुं तु शब्दः प्रयुक्तः वर्तते। अव्ययीभावादतोऽन्तपञ्चम्याः इत्येव उक्तौ तु अदन्तात् अव्ययीभावात् परस्य पञ्चमी भिन्नस्य सुपः लुकः अपवादः अमादेशः स्यात् इत्येव लभ्येत। एवं सति पञ्चम्याः अमो भावे अव्ययादाप्सुपः इति लुक् स्यात्, अतः लुङ् निषिध्यते इत्यास्तां तावत् इत्युच्यते। लुङ् निषिध्यते एव इति। अतः नाव्ययीभावादतोऽन्तपञ्चम्याः इति यथा सूत्रितं वर्तते तथैव सूत्रमपेक्षितं वर्तते, अन्यथा इष्टप्रयोगापत्तिः जायते इति भावः। समीचीनं। ततः अपदिशम् इति साध्यते, मूले अस्ति खलु, दिशोर्मध्ये अपदिशं कथयति। पञ्चमी भिन्नविभक्तीनाम् उदाहरणं नाम सर्वत्र प्रथमायाः एकवचने अपदिशं, द्विवचने अपदिशं, बहुवचने अपदिशम् इत्येव। ततः द्वितीया अपदिशम् अपदिशम् अपदिशं, तृतीया अपदिशम् अपदिशम् अपदिशं, चतुर्थी षष्ठी अपदिशम् अपदिशं, सप्तमी अपदिशम्, अष्टमी अपदिशम् अपदिशं, सर्वत्र अपदिशम्। पञ्चम्यां तु तथा न, तत्र तु अपदिशात् अपदिशाभ्याम् अपदिशेभ्यः इति भवति इति भावः। पञ्चम्यास्तु अपदिशात् इत्युदाहार्यम् अपदिशादि नैव अपदिशात् इत्युदाहार्यं पञ्चम्यास्तु, द्विवचनेपि बहुवचनेपि। अग्रे उच्यते, यद्यपि नपुंसकहरस्वत्वेनापि एतत् सिद्ध्यति, हरस्वो नपुंसके प्रातिपदिकस्य, एवं खलु, यतो हि नपुंसकत्वं वर्तते। कथयति अव्ययीभावश्चेति नपुंसकत्वस्य वक्ष्यमाणत्वात्, एकं सूत्रमिति वर्तते अव्ययीभावश्च, तेन अस्य नपुंसकत्वम् उच्यते। एवं खलु, अव्ययीभावः इति अधिकारसूत्रमेकं वर्तते, अव्ययीभावश्च, येन अव्ययत्वम् अव्ययीभावसमासस्य उच्यते। एकम् अन्यत् सूत्रम् अव्ययीभावश्च, तेन नपुंसकलिङ्गत्वमपि अस्य उच्यते। अग्रे उच्यते, अग्रे वक्ष्यते तत्। तथापि अत्र कः पक्षः प्रचलति तत्र विचारः भवतु। तथापि गोस्त्रियोरुपसर्जनस्य इति सूत्रं चित्रगुः अतिखट्वः इत्याद्यर्थम् आवश्यकम् इति इहाविन्याय्यत्वादुपन्यस्तम् इति। तदेवम् अव्ययम् इति भाष्य अदृष्टेनापि योगविभागेन अपदिशम् इति रूपसाधनं वृद्धसम्मतम् इत्यत आह। अपदिशम् इति रूपसाधनं वृद्धसम्मतमेव इत्यतः अतः कथयति। किं कथयति पश्यन्तु। क्लीबाव्ययमिति नाम अव्ययमिति योगविभागः यः एतेन कृतः वर्तते खलु, सः भाष्येनोक्तः वर्तते। एषः अतिरिक्तः यत्नः ग्रन्थकारस्य। तर्हि अपदिशमिति रूपं कथं साध्येत इत्यतः किमाह मूले पश्यन्तु, क्लीबाव्ययं त्वपदिशं दिशोर्मध्ये विदिकस्त्रियां कोशप्रामाण्यं स्वीकृत्य तेन इत्थमत्र प्रतिपाद्यमानं वर्तते इति भावः। कोशे अपदिशम् इत्यस्य नपुंसकलिङ्गे अपि च अव्ययकोटौ अन्तर्भावः कृतः वर्तते।
एवं च तर्हि भाष्ये यदि तत्र नाम योगविभागः अपदिशम् इति सूत्रार्थः इति प्रयोगसिद्ध्यर्थः योगविभागः नैव दृश्यमानः अस्ति तर्हि तत्र अस्य शिष्टस्य प्रयोगस्य साधनाय दीक्षितेन योगविभागाश्रयः अत्र कृतः वर्तते इति। अतः प्रकृतस्थले कृतः योगविभागः भाष्येन न दृश्यते, परन्तु शिष्टप्रयोगः अपदिशम् इति कृत्वा कोशादिषु रूढम् इति कृत्वा तस्य साधनाय काचित् युक्तिः दीक्षितेन अत्र प्रतिपादिता वर्तते। एतेन अस्माभिरपि इत्थम् अवगन्तव्यं यत् तत्र नाम एवमेव अन्ये अपि तत्र शिष्टैः प्रयुक्ताः प्रयोगाः सन्ति, येषां साक्षात् सिद्धिः न जायमाना वर्तते, तर्हि तेषाम् एवं योगविभागादिना अथवा प्रचोदनादिगणपाठसामर्थ्यात् कर्तव्यः इति भवतु इति एतावान् विशेषः कश्चन अत्र दृष्टः। इदानीम् अग्रे सूत्रं वर्तते। एतत् प्रयोगे एव तस्य सूत्रस्य नाम अपदिश इति शब्दसम्बद्धमेव सूत्रं, यद्यपि केवलम् एतत् सम्बद्धमेव इति न, अन्येषां प्रयोगाणामपि सम्बन्धः अत्र भवति, परन्तु इतोपि कश्चन विशेषः अपदिश इति शब्दे वक्तव्यः इति कृत्वा अग्रिमं सूत्रम् उच्यते। व्याख्याता इङ्गितं करोति तृतीया, मूले पश्यामश्चेत् तृतीया सप्तम्योर्बहुलम् इत्युच्यते। तत्र तृतीया इति प्रथमान्तं भवति, प्रथमाविभक्तेः एकवचनान्तं भवति, एवं खलु। ततः सप्तम्योः बहुलं नैव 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 तथा नास्ति। तृतीया सप्तम्योः इति एकं पदमस्ति मम पुस्तके। मूले तृतीया सप्तम्योः इति पदे इति समस्तपदे किञ्चित् मध्ये असंहिता दृश्यते। समस्तपदमेव इदम्, अतः अत्र संहिता कार्यैव सम्यक्। अतः तृतीया सप्तम्योः इति तत्र षष्ठीविभक्तिः द्विवचनान्तं भवति, बहुलम् इति प्रथमान्तं भवति। तृतीया च सप्तमी च तृतीया सप्तम्यं तयोः तृतीया सप्तम्योः इति इतरेतरयोगद्वन्द्वसमासः अत्र भवति। सम्यक्। ततः अग्रे उच्यते नाव्ययीभावात् ततोऽन्तो पञ्चम्याः इत्यस्मात् अत इत्यनुवर्तते। तदाह अदन्तादिति मूले अवलोक्यते। अदन्तात् अव्ययीभावात् तृतीया सप्तम्योर्बहुलमं भावः स्यात्। बहुलम् अम्भावः भवति। बहुलपदार्थश्च अस्माकं कृते नूतनः नास्ति। अस्मिन् विषये अस्माभिः पूर्वमपि पठितं वर्तते। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः क्वचिद्विभाषा क्वचिदन्यदेव विधेर्विधानं बहुधा समीक्ष्य चतुर्विधं बाहुलकं वदन्ति इत्येवम्। एवं खलु। अतः प्रकृते तत्र बहुलम् एषः अम्भावः तृतीया सप्तम्योः भवति इति। तर्हि अमादेशाभावे तु नाव्ययीभावादतोऽन्तो पञ्चम्याः इति अलुकु वानवः। ननु वेति सिद्धे किं बहुलग्रहणेन इत्यतः बहुलग्रहणादिति मूले अवलोक्यताम्। आदौ उदाहरणानि प्रदत्तानि। अपदिशम् अपदिशे अपदिशेन अपदिशम् अपदिशेन। अपदिशम् इत्यत्र अम्भावः भवति बहुलग्रहणसामर्थ्यात् क्वचित् नापि भवति। तत्र तृतीया तथैव श्रूयते अपदिशेन। एवमेव अपदिशम् इति
अम्भावः जातः क्वचित् नापि भवति, अपदिशे इति भवति इति भावः। सम्यक्। इदानीम् उच्यते बहुलग्रहणात् सुमद्रम् उन्मत्तगङ्गम् इत्यादौ सप्तम्याः नित्यमम्भावः इत्यस्ति। अत्र नित्यमेव अम्भावः। अत्र विकल्पः नास्ति। सप्तम्याः सुमद्रम् उन्मत्तगङ्गम्, कुतः? क्वचित् प्रवृत्तिः क्वचित् अप्रवृत्तिः, क्वचित् विभाषा क्वचिदन्यदेव इति खलु वयं जानीमः। अतः प्रकृते अयं भवति कश्चन विशेषः। समीचीनम्। ततः अग्रे कथयति, तदेवम् अव्ययम् इति योगं विभज्य व्याख्याय तदुत्तरखण्डं व्याख्यातुमुपक्रमते। एवं खलु द्वितीयं सूत्रं योगविभागात् परं यत् कृतं किं विभक्तिरित्यादेरयमर्थः, मूले उक्तं खलु विभक्ति इत्यादेरयमर्थः, अर्थात् तदेव विभक्तिसमीपसंवृद्धिवृद्ध्यर्थाभावात्यासंप्रतिवृद्धिप्रादुर्भावपश्चाद्यथानुभूतियोगपद्या सादृशयौगपद्यसादृशसम्पत्तिसाकल्यान्तवचनेषु इति द्वितीयं सूत्रं वर्तते। अस्य पदच्छेदः अस्माभिः दृष्टः। के अर्थाः अत्र सन्ति उक्ताः तदप्यस्माभिः दृष्टम्। उच्यते अग्रे, विभक्तीत्यनेन विभक्त्यर्थः विवक्षितः। उच्यन्ते इति वचनाः अन्ते सन्ति खलु, साकल्यान्तवचनेषु उच्यन्ते इति वचनाः कर्मणि जुट् परिगणयति पश्यन्तु। विभक्ति समीपसंवृद्धि वृद्धि अर्थाभाव अत्यय असम्प्रति शब्दप्रादुर्भाव पश्चात् यथा आनुपूर्व्य यौगपद्य सादृश्य सम्पत्ति साकल्य अन्त एतेषां षोडशानां द्वन्द्वः ते च वचनाश्च इति विग्रहः। विभक्त्यर्थादिषु वाच्येषु इत्यर्थः। अव्ययीभावः समासः इति चाधिकृतम् इत्यनयोः द्वयोः अत्र अधिकारो भवति इति भावः। तदाह विभक्त्यर्थादिष्विति सूत्रार्थः द्रष्टव्यः। योगविभागानन्तरं द्वितीयः खण्डः यः लब्धः तस्य सूत्रार्थः अत्र उच्यते। किमुच्यते? विभक्त्यर्थादिषु वर्तमानम् अव्ययं सुबन्तेन सह समस्यते इत्युच्यते। सः अव्ययीभावः इति। एवं खलु इति कश्चन विशेषः। अग्रे उच्यते, विभक्तौ तावत् हरौ इत्यधिहरी, नाम विभक्त्यर्थे उदाह्रियते। हरौ इत्यधिहरी कथयति, विभक्त्यर्थे प्रथमम् उदाह्रियते इत्यर्थः हरौ इति। कथयति, हरौ इति लौकिकविग्रहः। खलु कथयति, तेन यावद् अवगम्यते, हरौ इति लौकिकविग्रहः, तेन यावत् अवगम्यते तावदेव अधिहरिः इति समासेनाप्युच्यते इत्यर्थः। भेदो नास्ति। कथयति, अधिशब्दस्य हरौ इत्यनेन अव्ययीभावसमासे सुब्लुकी समासविधौ अव्ययम् इति प्रथमानिर्दिष्टत्वात् अधेः पूर्वनिपाते समासात् उत्पन्नस्य सुपः अव्ययादाप्सुपः इति लुगिति भावः। एवं खलु अधिहरि इति आयाति। ननु लौकिकविग्रहवाक्ये समस्यमानः अधिशब्दः कुतः नोपात्तः इत्यतः सप्तम्यर्थस्यैवात्र द्योतकः अधिरिति मूले उक्तं खलु। अधिः अथवा अधि इति यद्वर्तते अव्ययं
तद् सप्तम्यर्थस्य एव द्योतकं वर्तते, अथवा अदितिशब्दविशेषः सप्तम्यर्थस्य द्योतकः भवति इति कथयति। तथा च अधिद्योत्यार्थस्य अधिकरणत्वस्य सप्तम्या एव उक्तत्वात् अधिद्योत्यार्थस्य अधिकरणत्वस्य सप्तम्या एव उक्तत्वात् अधिशब्दो न पृथगुपात्तः अधिशब्दः पृथक् न गृहीतः। नित्यसमासतायाः वक्ष्यमाणत्वेन स्वपदविग्रहानौचित्यादिति भावः। नित्यसमासः एषः वर्तते, तद्वक्ष्यते, तद्विषये वक्ष्यते। अतः स्वपदविग्रहः न भवति, नाम लौकिकविग्रहे अधिशब्दः अत्र वक्तुं न शक्यः इति भावः। अत एव अस्वपदविग्रहः नित्यसमासः इति काचित् चर्चा पूर्वमपि विहिता, विस्तरेण अग्रेपि वक्ष्यते। एवं खलु अग्रे उच्यते कश्चन विशेषः। ननु हरौ इति परिनिष्ठितसन्धिकार्यस्य समासे सति औ इत्यस्य सुपोलुकी समासे रेफात् इकारः कुतः श्रूयेत इत्यतः हरिङि इति मूले अवलोकितं। हरिङि अधि इति अलौकिकविग्रहवाक्यं कथयति। सन्धिकार्यात् प्राक् अलौकिकविग्रहवाक्ये एव समासप्रवृत्तेः प्रत्ययोत्तरपदयोश्चिति भाष्यसम्मतत्वादिति भावः। सन्धिकार्यात् पूर्वमेव अलौकिकविग्रहवाक्ये एव समासप्रवृत्तिः कर्तव्या इति भाष्यसिद्धान्तः कश्चन वर्तते। यथा चैतत् तथा भूतपूर्व इत्यत्रापि अनुपदमेव उक्तम्। तत्रापि वयम् उक्त्वा आगताः स्मः इति व्याख्याता तत्र कथयन् अस्ति। सम्यक्। अग्रे कश्चन विचारः। ननु अधिना निपातेन, निपातः वर्तते अधिः इति अथवा अधीति, कथयति। ननु अधिना निपातेन अधिकरणत्वस्य उक्तत्वात् वा कथं हरु इति सप्तमी इत्यतः अत्र निपातेन इति मूले पश्यन्तु। अत्र निपातेन अभिहितेऽपि अधिकरणे वचनसामर्थ्यात् सप्तमी इत्युच्यते। निपातेन अभिधानं न भवति इति नागेशेन खण्डितं खलु। कारकप्रकरणे अस्माभिः पठितमासीत्। विषवृक्षोऽपि सम्प्रति तत्र छेत्तुम् असाम्प्रतमिति पठितं खलु। तथापि दीक्षितमतमिदम्। अत्र निपातेन अभिहितेऽपि अधिकरणे वचनसामर्थ्यात् सप्तमी, वचनसामर्थ्यादेव सप्तमी भवति इति। कथयति। वचनेति नाम सुपा इत्यनुवृत्त्या सुबन्तेन अत्र समासविधिसामर्थ्यात् सप्तमी स्यादेव भावः। तदेव कथयति अग्रे। वस्तुतस्तु अनभिहितसूत्रभाष्ये तिङ्कृत्तद्धितसमासैः इत्येव परिगणनं दृष्टम्। अतः निपातेन अधिना अभिहितेऽपि अधिकरणत्वे सप्तमी निर्बाधः। एवं खलु। अतः अस्य विषयस्य अपेक्षैव नास्ति अत्र, अस्य विचारस्य इति भावः। अयं विचारः पूर्वं कृतः अस्ति, अतः अत्रत्यस्य विषयस्य सरलतया अवगमनं भविष्यति इति अहं भावयामि। कथयति। विषवृक्षोऽपि संवर्ध्य स्वयं छेत्तुमसाम्प्रतमित्यत्र तु एष्टव्य इत्यध्याहार्यम् इति पूर्वमेव उक्तं। कृता अभिधानाद् विषवृक्षात् द्वितीया न भवति। न च कृत्तद्धितसमासैः परिगणनं भाष्ये प्रत्याख्यातमिति वाच्यं कटं करोति भीष्मम् उदारं दर्शनीयम् इत्यत्र परिगणनफलस्य अन्यथा सिद्धेः एव तत्रोक्तत्वादित्यास्तान् तावत्। अयमपि विचारः अस्माभिः सर्वोऽपि विस्तरेण यथावत् तत्र प्रायः कर्मणि द्वितीया इत्यत्र चिन्तयामि। क्वचिन्निपातेनाप्यभिधानम् इति यद्वचनमुक्तं तत्र विचारितः अयं सर्वो विचारः। समीचीनम्।
एवं चेत् इदानीं प्रकृते तर्हि एतावता किं लब्धं हरिङि अधि इति अस्ति खलु तत्र अलौकिकविग्रहवाक्यमिदं लौकिकविग्रहवाक्यं तु हरौ इत्युक्तमेव अव्ययं विभक्तिसंयुक्तं इत्यनेन समासः प्रातिपदिकसंज्ञा सुबुलुकु हरि अधि इति आयाति अव्ययम् इत्यस्य पूर्वनिपातः भवति तत् सत्यं ततः प्रकृते सूत्रमुच्यते अव्ययीभावश्च इत्यस्ति अधिहरि इति रूपं तु सिद्धं सम्यक् तत्र तु क्लेशः एव नास्ति तस्य सिद्धिः जाता इदानीम् अग्रे अधिगोपम् इति रूपं साधनीयं वर्तते तत्र कश्चन विशेषः उच्यमानः वर्तते तत्र अव्ययीभावसमासनिष्पन्नस्य अथवा अव्ययीभावसमासे निष्पन्नस्य समस्तपदस्य तत्र नाम नपुंसकत्वं भवेत् तस्य अपेक्षा अधिगोपम् इति रूपस्य साधनाय अनुभूता भविष्यति अतः अनुपदमेव वयं द्रक्ष्यामः अतः तदर्थम् अव्ययीभावश्च अव्ययीभावः इति प्रथमाविभक्तेः एकवचनान्तं भवति च इति च तत्र अव्ययपदं भवति सम्यक् किमुच्यते अयं नपुंसकं स्यात् इति अव्ययीभावसमासः नपुंसकं भवति नाम नपुंसकलिङ्गं तस्य भवति कथयति स नपुंसकम् इत्यतः तदनुवृत्तेरिति भावः नपुंसकत्वस्य फलमाह किमर्थं नपुंसकसंज्ञा अस्य इति चेत् अधिगोपम् इति साधनीयं खलु तत्र गोपी इति अलौकिकविग्रहः इति लौकिकविग्रहः गोपा ङि अधिसु इति अलौकिकविग्रहः प्रातिसंज्ञा समासः प्रातिसंज्ञा सुब्लुक् अधिगोपा इति अवशिष्यते ततः तस्य अधिगोपा इत्यत्र विद्यमानस्य आकारस्य ह्रस्वः क्रियते अधिगोप तदनन्तरं नाव्ययीभावात् ततो पञ्चम्याः तृतीया सप्तम्या बहुलम् अधिगोपमिति रूपं सिद्ध्यति इति अग्रे वक्ष्यते स्पष्टार्थम् आदुमेव उक्तम् अस्तु इदानीं व्याख्या किं कथयति पश्यामः गोपायति इति मूले पश्यन्तु गोपायति इति गाः पाति इति वा गोपाः इत्यस्ति कथयति गोपायति इति रक्षति इत्यर्थः गुपूरक्षणे विच् इति कथयति गुपूरक्षणे इति धातुः भवति ततः विच् प्रत्ययः भवति अन्येभ्यो दृश्यते इति अग्रे पठिष्यते कथयति आयादय आर्धधातुके वा इति आयप्रत्ययः अस्मिन् विषये अग्रे पठिष्यते तिङन्तेषु पठिष्यामः एतत् सूत्रं लोपो व्योर्बलि इति यलोपः सम्यक् अकारस्य अतो लोपः इत्यनेन लोपः भवति सम्यक् धातोः गुणः तु भवत्येव वेरप्रक्तस्य इति वलोपः विचः यः वा अवशिष्यते तस्य लोपः भवति गोपा शब्दः आकारान्तः एवं रीत्या गोपा इति आकारान्तः शब्दः सिद्ध्यति अग्रे कथयति गाः पाति इति नाम व्युत्पत्त्यन्तरप्रकारोऽपि कश्चन उक्तः वर्तते खलु मूले व्युत्पत्तेः प्रकारान्तरमपि मूले उक्तं खलु गाः पाति इति वा तत्र कथयति पातेर्विचि उपपदसमासे गोपाशब्दः इति भावः नाम द्वेधा गोपाशब्दः सिद्ध्यति सम्यक् कथयति अधिगोपं कथयति विभक्त्यर्थे अव्ययीभावसमासेषु लुकि नपुंसकत्वे ह्रस्वत्वे अर्थात् ह्रस्वो नपुंसके प्रातिपदिकत्वे ह्रस्वत्वे सति नाव्ययीभावात् तोन्तु पञ्चम्याः इत्यमी पूर्वरूपमिति भावः पूर्वरूपं भवति सम्यक् अग्रे उच्यते गोस्त्रियोरुपसर्जनस्य इति तु नात्र प्रसज्यते तस्य तु अत्र प्रवृत्तिः न भवति कुतः स्त्रीप्रत्ययां तत्त्वाभावात् इति
स्त्रीप्रत्ययः नास्ति, प्रत्ययः अत्र अन्ते नास्ति, अतः तस्य अत्र प्रवृत्तिः नास्ति। अतः एतादृशेषु प्रयोगेषु अस्य नपुंसकत्वस्य अपेक्षा आपतिता येन कारणेन तत्र ह्रस्वोनुपुंसकप्रातिपदिकस्य इत्यनेन ह्रस्वविधानम् अपि अत्र जातं। सम्यक् इत्यस्य कश्चन विषयः इति विभक्त्यर्थे उदाहरणद्वयम् अत्र अस्माभिः साधितम्। अधिहरि इत्यपि साधितम्, अत्र अधिगोपम् इत्यपि च साधितम्। समीचीनम् इति कश्चन विशेषः। इदानीम् अग्रे अन्यः अर्थः अत्र विचार्यते, उच्यते। सः अर्थः भवति सामीप्यार्थः। नाव्ययीभावादतोऽन्तु पञ्चम्याः अपि च तत्र तृतीया सप्तम्योर्बहुलम् इत्यादि विषयान् अपि तत्र वयं मनसि स्थापयामः। सामीप्यार्थः अस्ति खलु, समीपार्थः तत्र उदाह्रियते। समीप इति मूले उक्तं खलु, किं समीपे कथयति। समीपार्थकाव्ययस्य समासे उदाहरणं वक्ष्यते इत्यर्थः। कृष्णस्य समीपमिति, कृष्णस्य समीपम् उपकृष्णम् इत्यस्ति, एवं खलु। कथयति लौकिकविग्रहवाक्यमेतत् मूले यदुक्तम्। अलौकिकविग्रहवाक्यं कथम्? उपकृष्ण ङस् अथवा कृष्णस् उप एतस्मात् विभक्तिः एतदर्थं नोच्यते, यतोहि अव्ययादाप्सुपः इत्यनेन तत्र सुपः लुक् जातः भवति। अतः अग्रे कथयति, अत्र समस्यमानस्य उपशब्दस्य स्थाने समीपमिति प्रयुक्तम्, एवं खलु। समीपमिति प्रयुक्तं वर्तते। कृष्णस्य उप इति तु न विग्रहः, नित्यसमासत्वेन अस्वपदविग्रहौ चित्यात्। अस्मिन् विषये पूर्वं चर्चा कृता अस्ति। एवं उपकृष्णम् इति भवति, एवं खलु। अपि च तदेव नाव्ययीभावादतोऽन्तु पञ्चम्याः तृतीया सप्तम्योर्बहुलम् इत्यादिकं सर्वमपि पूर्ववदेव अत्र अवगन्तव्यम्। सम्यक्। इदानीम् अग्रे कश्चन विचारः अत्र क्रियमाणः वर्तते। कथयति, ननु समयाग्रामं निकषालङ्काम् आराद्वनात् इत्यत्रापि समयाद्यवयवानां, क्षन्तव्य, समयाद्यव्ययानां समीपार्थकत्वात् अव्ययीभावः स्यात्। अभितः परितः समया निकषाः प्रतियोगे इत्यत्र इमानि एतेषां योगे द्वितीयविधानं पठितं खलु। सम्यक्। अव्ययप्रकरणे अपि एतेषाम् अस्माभिः क्वचित् पठनं कृतमिति स्मरामि। समीचीनं। कथयति, ततश्च ग्रामं समया ग्रामं निकषा वनादारात् इति प्रयोगो न स्यात्, नित्यसमासः स्यात्, समासः स्यात् खलु। कथयति, कुतः? अव्ययीभावसमासे अव्ययस्य पूर्वनिपातनियमादित्यत आह। समयेति मूले पश्यन्तु किं कथयति। समया ग्रामं निकषालङ्काम् आराद्वनात् इत्यत्र तु नाव्ययीभावः। कुतः न? अभितः परितः वार्तिकं पठितं खलु। अभितः परितः समया निकषाः प्रतियोगेऽपि अन्यारादिधृते दिक्शब्दान् चूत्रपदाजाहियोक्ते इति द्वितीया पञ्चम्योर्विधानसामर्थ्यात्। कथयति व्याख्याता, समया ग्रामं निकषालङ्काम् आराद्वनात् इत्यत्र शेषषष्ठ्यां सत्यामपि अव्ययीभावसमासे सति प्रातिपदिकावयवत्वात्
उपपदविभक्त्योः द्वितीयापञ्चम्योः षष्ठ्या वालुकिसमासात् प्रातिपदिकार्थादिविवक्षायां सर्वासु विभक्तिषु जातासु यथा यथम् अम्भवे तद्विकल्पे च समयाग्रामं निकषालङ्काम् आराध्वनं समयाग्रामेण निकषालङ्केन आराध्वनेन समयाग्रामे निकषालङ्के आराध्वने इति स्यादेव। ततश्च द्वितीयापञ्चम्योर्विधिर्व्यर्थः स्यात् षष्ठीवगतार्थत्वात्। एवं खलु विषयः अयमेव, नाम यदि अत्रापि समासः स्यात् तर्हि तत्र तत्र कृतं विभक्तिविधानं केन, तदेव अवितः परितः प्रतियोगेऽपि अपि च अन्यारादिर्ते दिग्शब्दान् चतुर्पदाजा हि युक्ते आरादिति शब्दयो अव्यये योगे तद्विभक्तिविधानमेव व्यर्थं स्यात्। षष्ठ्या एव कृतार्थत्वं स्यात्। कथञ्चित् नित्यसमासस्तु भवत्येव अव्ययीभावसमासः वर्तते, अतः तद्विभक्तिविधानं व्यर्थं स्यात्। अतः तद्विभक्तिविधानसामर्थ्यात् अथवा तद्विभक्तिविधानद्वयं व्यर्थं सत् इदं ज्ञापयति यद् अत्र समासो न भवति, अन्यथा विभक्तिविधानमेव व्यर्थं स्यात्। एवं खलु इत्यस्ति कश्चन विशेषः। अग्रे अपि च इतोपि कथयति, न च समासात् पुनः उपपदविभक्ति द्वितीयासप्तम्यौ शङ्क्ये। समासः पुनः उपपदविभक्ति के द्वितीयापञ्चम्यौ शङ्क्ये सकृत्प्रवृत्तयोः पुनः प्रवृत्त्ययोगात्। सकृत्प्रवृत्तिः यदि जाता तर्हि पुनः प्रवृत्तिः न भवति। अग्रे कथयति, वस्तुतस्तु मध्यार्थकसमयाशब्दयोगे द्वितीयाविधानस्य दूरार्थकात् शब्दयोगे पञ्चमीविधानस्य चरितार्थत्वाद् इदमयुक्तम्। एवं खलु न चैवं सति समयाग्राममित्यादौ अव्ययीभावः शङ्क्यः अभ्भक्ष इत्यादाविव। एवं खलु अप एव भक्षयति, अभ्भक्ष इत्यादाविव विभक्त्यर्थसमीपादिमातृवृत्ति अव्ययस्य एव ग्रहणात् समयानिकषा आरात् शब्दानां च अधिकरणशक्तिप्रधानतया समीपमात्रवृत्तित्वाभावात् ग्रामस्य समीपे हि तेषाम् अर्थः। उपशब्दस्तु तन्मात्रवाची उपकृष्णं भक्ताः इत्यत्र कृष्णसामीप्यवन्तः इति बोधात् इति। तदेव विविधाभिः युक्तिभिः इदमेव तत्र प्रतिपादितं वर्तते यत् नाम अस्माकं तत्र सर्वाणि अपि अव्ययानि अव्ययीभावसमासकोटौ गृहीतुं नैव शक्यन्ते। सद्यः वस्तुतः अत्र समयानिकष आरात् एतेषां त्रयाणां विषये एव उक्तम्। अव्ययान्तरसन्दर्भे अपि विमर्शः कर्तव्यः। अव्ययानि बहूनि सन्ति, बहुविधानि च सन्ति। सर्वाण्यपि अव्ययानि अव्ययीभावसमासकोटौ अथवा अव्ययीभावसमासे स्वीकर्तुं शक्यानि इति तु तत्र नितान्तं द्रष्टव्यमेव सम्यक्। सद्यः अव्ययत्रयं स्वीकृत्य अत्र विमर्शः कृतः। यदि नाम एतादृशः एव विचारः तत्र तत्र अपि नास्ति, विभक्त्यादयः अर्थाः अपि वर्तन्ते, तर्हि नूनमेव समासः कर्तुं शक्यते। परन्तु तत्रापि विशेषविभक्तिविधानं विहितं वर्तते, तस्य वैयर्थ्यं जायमानम् अस्ति। तर्हि वैयर्थ्यसामर्थ्य तद्वैयर्थ्यत्वात् समासविधानाभावः तत्रापि अस्माभिः अवगन्तव्यः। तत् यथा यथा प्रयोगः अस्माकं पुरतः आगच्छति तथा तथा निर्णेतव्यं भवति। सम्यक्। तर्हि विभक्त्यर्थे इदमुक्तम्। अव्ययं विभक्तिसमीप तत्र समीपार्थे अपि दृष्टम्। इदानीम् अव्ययं विभक्तिसमीपे समृद्ध्यर्थः अग्रिमः वर्तते। कथयति मद्राणां समृद्धिरिति।
मूले पश्यतु मद्राणां समृद्धिः सुमद्रं कथयति। सम् इति अव्ययपर्यायः समृद्धिशब्दो विग्रहवाक्ये ज्ञेयः। एतत् सूत्रविहितसमासस्य नित्यतया अस्वपदविग्रहः एवमग्रेपि ज्ञेयम्। अस्तु, तर्हि मद्राणां समृद्धिः नाम सम्पन्नता इति लौकिकविग्रहवाक्यम्। अलौकिकविग्रहवाक्यं मद्र आं सम्, समृद्ध्यर्थकः सम् इति अव्ययशब्दः अत्र भवति, अथवा अव्ययम् अत्र प्रयुज्यते समृद्ध्यर्थे। सम्यक्। ततः अत्रापि किं सम् मद्राणां समृद्धिः इति खलु उक्तम्? सत्यं सम्यक् उक्तं। तर्हि सम् मद्र इति भवति। तदेव समासः प्रातिपदिकसंज्ञा सुब्लुक् पूर्वनिपातविचारः विशिष्टत्वात् पुनः सुबुत्पत्तिः, ततः नाव्ययीभावात् ततोऽन्तो पञ्चम्याः नाम अव्यादाप्सुपः इति न सुब्लुक् प्राप्तः भवति, परन्तु नाव्ययीभावात् ततोऽन्तो पञ्चम्याः तृतीया सप्तम्योर्बहुलम् इति सर्वत्रापि एषा प्रक्रिया तु समर्थव्यैव अव्ययीभावप्रकरणे। अतः एषा प्रक्रिया इतः अग्रे पुनः पुनः कदाचित् अहं नापि वदेयं, परन्तु सः विषयः स्वतैव अवगतः भवति इति अस्माभिः बुद्धौ तत्र आदौ एव इदं स्पष्टीकृत्यैव अग्रे गन्तव्यं। सम्यक्। समद्रम् इति कथयति। सर्वत्र सुब्लुकादिपूर्वज्ञेयम्। अस्तु, सम्यक्। समृद्धाः मद्राः सम्मद्राः इत्यादौ तु नाव्ययीभावः वचनग्रहणसामर्थ्येन अव्ययार्थप्राधान्ये एव तत्प्रवृत्तेः इति भाष्ये स्पष्टम्। समृद्धाः मद्राः, अत्र सम् इति एतस्य अव्ययस्य अर्थप्राधान्यं न भवति। अत्र तु मद्राणाम् अर्थप्राधान्यं वर्तते। सम्मद्रम् इत्यत्र अव्ययस्य अर्थप्राधान्यं भवति इति कृत्वा अतः प्रकृते अव्ययीभावसमासः न भवति इत्युच्यते। विरुद्ध्यर्थः अग्रिमः अर्थः वर्तते। तमर्थं पश्यामः। तत्र उच्यते यवनानां वृद्धिः इति। मूले अस्ति खलु यवनानां वृद्धिः दुर्यवनं। समृद्धेः अभावः वृद्धिः इत्युच्यते। अतः समृद्धेः विपरीतार्थः वृद्धिः इत्युच्यते। एवं खलु कथे दुर्शब्दार्थको वृद्धिशब्दो विग्रहे ज्ञेयः वा न वा? नाम लौकिकविग्रहे ज्ञेयः। अलौकिकविग्रहस्तु कथं? यवन आं दुर्, तावदेव वा न वा? तत्र का नाम वृद्धिः इति इतोपि कथयति। विगते इति व्याख्यातमूलं प्रति इङ्गितं करोति। अग्रे कथयति विगता रिद्धिः विरुद्धिः इत्युच्यते वा न वा? तर्हि प्रकृते विगता रिद्धिः विरुद्धिः इत्युक्तं खलु। कथयति अभावप्रतियोगिनीत्यर्थः। का रिद्धिः नाम विगता रिद्धिः नाम तदेव वृद्धिविशेषः, सम्पन्नता विशेषः इति भावः। व्याख्याता इतोपि स्पष्टीकरोति वृद्धेः अभावः वृद्धिः इति यावत्। वृद्धिः नाम तदेव वृद्धिविशेषः, समृद्धिपरकः वृद्धिविशेषः। सम्यक्।
कथयति न च अर्थाभावे अयम् इति भ्रमितव्यम्। एवं खलु, अर्थाभावः अग्रे पठिष्यते, तस्मिन् अर्थे इदम् अस्ति इति न भ्रमितव्यम्। अग्रे यथार्थः पठिष्यन्ते, यथार्थाः चत्वारः पठिष्यन्ते, तेषु इदं वर्तते इति तु न भ्रमितव्यम्। इत्युच्यते कुतः? समस्यमानपदार्थाभावस्य एव तत्र विवक्षितत्वात् इति। अत्र तु वृद्धिशब्दः न समस्यमानः खलु। समासः ययोः जायमानः वर्तते तौ तु दुर् इति एकः शब्दः, अपरश्च यवन इति शब्दः वर्तते। कथयति इह च यवनाभावस्य अप्रतीतेः, समस्यमानं यद् वर्तते तस्य अभावस्य प्रतीतिः अत्र नास्ति। यस्य अभावस्य प्रतीतिः वर्तते ऋद्धेः तत्तु समासकोटौ न प्रविशति, तत्तु अर्थकोटौ एव अस्ति इति भावः। तर्हि यवनीयवृद्ध्यभावस्यैव प्रतीतेः तदेव नाम यवनीयः यः वृद्ध्यभावः वर्तते तस्यैव अत्र प्रतीतिः जायते इति भावः। सम्यक् कथयति तद्ध्वनयन्नर्थाभावे उदाहरति इति। वा न वा? आम्, कथयति अग्रे। नैव, मया यथार्थेषु अर्थाभावः उक्तः खलु? न खलु, न खलु, तथा नास्ति। विभक्तिसमृद्ध्यर्थाभावः तत्तु सूत्रे एव साक्षात् वर्तते, क्षन्तव्यः, भ्रान्तः। यथार्थास्तु भिन्नाः चत्वारः अग्रे पठिष्यन्ते, भवतु नाम। अत एव अधुना स्मृतं, यदा साक्षात् दृष्टं। तद्ध्वनयन् अर्थाभावे उदाहरते, अर्थाभावे उदाहरणं प्रस्तूयते इति भावः। किमुच्यते? मक्षिकाणाम् अभावो निर्मक्षिकम् इति इत्यस्ति। तत्र मक्षिकाणाम् अभावः इति लौकिकविग्रहो भवति। अलौकिकविग्रहस्तु मक्षिका आम् अपि च निर्, तावदेव। मक्षिका आम् निर् इति, एवं खलु। ततः तदेव समासविधानं प्रातिपदिकसंज्ञा सुबुलुकु पूर्वनिपातः निर्मक्षिका इति भवति। तदनन्तरं वयं जानीमः अस्य तदेव उपसर्जनसंज्ञा भवति मक्षिका इत्यस्य अपि एकविभक्तिजा पूर्वनिपाते। ततः ह्रस्वो नपुंसके प्रातिपदिकस्य इत्यनेन ह्रस्वविधानमपि भवति, एवं खलु। ततः अग्रे उच्यते विग्रहे निर्शब्दसमानार्थकम् अभावपदमिति भावः इत्युच्यते। एवं खलु। कथयति घटः पटः न इत्यत्र तु नाव्ययीभावः, अत्र व्ययीभावः न भवति। कुतः? अर्थग्रहणसामर्थ्येन अत्यन्ताभावस्य एव विवक्षितत्वात्, अत्यन्ताभावः एव अत्र विवक्ष्यते। अन्यविधः अभावः अत्र उच्यते खलु, न्यायशास्त्रे पठ्यन्ते खलु, प्रागभावः, प्रध्वंस्वाभावः, अत्यन्ताभावः। अतः प्रकृते अत्यन्ताभावस्य एव विवक्षा वर्तते, अन्यविधः अभावः नात्र गृह्यते। घटः पटः न इत्यत्र तु अत्यन्ताभावः नास्ति इति कृत्वा अत्र अयं समासो न भवति। मक्षिकाणाम् अभावः इत्यादिषु अत्यन्ताभावः यः वर्तते तत्रैव अयं समासः इति भावः। सम्यक्। ततः अग्रे उच्यते हिमस्य अत्ययः अतिहिमम्। इदानीम् अत्ययार्थः अग्रे वर्तते, अर्थाभावार्थः तु पठितः, इदानीम् अत्ययार्थं पठामः। किमुच्यते? हिमस्य अत्ययः इति। तत्र
अत्ययः नाम ध्वंसः इति मूले वक्ष्यते अग्रे व्याख्याता कथयति अव्ययपर्यायः अतीति अतीत्यव्ययपर्यायः अत्ययशब्दो विग्रहे ज्ञेयः अतीति अव्ययपर्यायो वा अथवा अत्ययपर्यायो वा अत्ययपर्यायः इति वक्तव्यमिति चिन्तयामि अस्तु अतीति अव्ययम् अस्ति इति स्पष्टमेव अस्ति अस्तु कथयति अर्थाभाव इत्यनेन पौनरुक्त्यन्निरस्यति अत्ययो ध्वंसः नाम अत्र अर्थाभावः नास्ति अत्र अत्ययः नाम ध्वंसः वा न वा इत्यस्ति ध्वंसः नाम नाशः विनाशो वा कथयति अर्थाभावशब्देन अत्यन्ताभावः एव विवक्षितः तेन पटस्य परागभावः निष्पटम् इति न भवति इति भावः सम्यक् अग्रे उच्यते सूत्रे असम्प्रति अग्रे गतवान् वा अस्तु अस्तु तर्हि प्रकृते अतिहिमं नाम हिमस्य ध्वंसः इत्यर्थः नाशः यदा शीतकालः न भवति ग्रीष्मर्तुः भवति तदा आतपद्वारा तस्य जलरूपेण परिवर्तनं जायते तदा हिमस्य ध्वंसः एव खलु भवति अतः अतिहिमम् इति प्रयोक्तुं शक्यते इति प्रकृते तु उदाहरणानि प्रदत्तानि सन्ति नाम एकमेकम् उदाहरणं प्रदत्तं वर्तते अस्माभिः उदाहरणान्तराणि अत्र स्वयं चिन्तनीयानि विचिन्त्य तानि लेखनीयानि अथवा वाक्येषु भिन्नेषु वाक्येषु प्रयोगः तत्र द्रष्टव्यः सम्यक् विभक्तिसमीपसंवृद्ध्यर्थाभावात्यया सम्प्रति असम्प्रति इत्यर्थः वर्तते अग्रिमः सोऽपि अस्ति द्रष्टव्यः सम्यक् तत्र उच्यते सूत्रे असम्प्रति इत्यस्य सम्प्रति न युज्यते इत्यर्थः एवं खलु कथयति एतर्हि सम्प्रतीदानीम् इत्यमरः युजिक्रियान्तरभावेण एकार्धिभावान् मयि समासः क्व असम्प्रतीत्यत्र तदाह निद्रा सम्प्रति न युज्यते इति अतिनिद्रम् इत्यस्ति तर्हि निद्रा आम् सु अति इति विग्रहः अत्र कर्तव्यः निद्रा सम्प्रति न युज्यते अस्तु ततः तदेव प्रकृते अति इति अव्ययं प्रयुक्तं वर्तते गत उदाहरणे अत्ययार्थे आसीत् अधुना असम्प्रत्यर्थे अति इति वर्तते अतः अतिनिद्रम् अतिनिद्रा इति भवति सर्वम् अपि समासादिकार्यं कृत्वा ततः गोस्त्रीयोरुपसर्जनस्य तेन ह्रस्वः भवति अतिनिद्रा ततः नाव्ययभावात् ततों तु पञ्चम्याः तृतीया सप्तम्योर्बहुलम् इत्यादिकं कृत्वा अतिनिद्रम् इति सिद्ध्यति इति भावः समीचीनम् अग्रे व्याख्याता कथयति अति इति अव्ययस्य असम्प्रत्यर्थकस्य स्थाने सम्प्रति न युज्यते इति विग्रहवाक्यं ज्ञेयम् एवं खलु इत्यस्ति तर्हि विभक्तिसमीपसंवृद्धिः वृद्ध्यर्थाभावात्यया सम्प्रति शब्दप्रादुर्भावः इति अग्रिमः अर्थः भवति एवं खलु कथयति सूत्रे शब्दप्रादुर्भाव इत्यनेन शब्दस्य प्रकाशनं विवक्षितम् तदा हरिशब्दस्य प्रकाश इति हरि इति सम्यक् तद् हरि ङस् इति इति अव्ययं प्रकृते
शब्दप्रादुर्भावार्थे प्रयुक्तं वर्तते। कथयति इतीत्यव्ययं शब्दप्रकाशे वर्तते तस्य हरिशब्देन स्वरूपेण षष्ठ्यन्तेन समास इति भावः। अत्र अदन्तत्वं नास्ति, अधिहरीतिवत्। अतः नाव्ययीभावात् त्वं तृतीया सप्तम्योर्बहुलमिति वा अत्र न प्रवर्तते। अस्तु, पश्चादर्थः अग्रे वर्तते, तमर्थं वयम् अग्रिमे पाठे पठिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासेषु अव्ययीभावप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।